भगवान भीष्म भवान् भीष्मश्च कर्णश्च कृपश्च समितिं च यः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थेत्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः दृष्ट्वा अपर्या तु दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् ऋषिकेशः ऋषिकेशः एवमुक्तो ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये ऋषिकेशः एवमुक्तो नदर वन ऋषिकेशः एवम उक्त ऋषिकेशः यू सेड अनदर ऋषिकेशः एवं पांचजन्यम् पांचजन्यो हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रं दध्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयो राजा कुन्तीपुत्रो युधिष्ठिरः युधिष्ठिरः नकुलसहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विर धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान्तद्मुः पृथक् पृथक् सघोषोद्धार्तराष्ट्राणां हृदयानि व्यधारयत् न हृदयानि व्यदा न व्यधा हृदयानि व्यधारयत् नभश्च पृथिवी चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः नो कपिध्वजः प्रवृत्ते शस्त्रसंपाते धनुरुद्यम्य पाण्डवः हृषीकेशं तदा वाक्यम् इदमाहमहीपते महारथः महारथ द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् अनदर महारथः द्रुपदश्च लेट यू महारथः सेड नाउ लेट यू सेड नाउ अनदर महारत्न One second, let me think question. Maharatha. यू सेड द्रुपदश्च महारथः आफ्टर दैट व्हाट डिड यू से
After that, what did you say? Drupadascha Maharathaha. After that, Yes. continue that verse. I remembered something, but then it was the wrong one. I No, thought it that was was correct. Evamukta Prashik. Oh, sorry. It's like Evamukta. No. Just now you said, right? Drupadascha Drishta Maharathaha. ketushche Drishta. The. Drishta केतुश्चेकितानः ketushche kitanah काशीराजश्च नाउ वीर गिव मी अनदर वन. वन इज महा धृष्टकेतु, अनदर इज दैट यू सेड. दृष्टकेतुश्चेकितानः नाउ गिव मी अनदर वन. वन इज दिस धृष्टकेतुश्चेकितानः. दृष्टद्युम्नो हाँ, विराटश्च सो वेर इज सात्यकी दैट, सो वेर इज दैट, व्हाट महारथा इट इज, दिस इज द्रुपदश्च महारथा. व्हाट इज द अदर वन? शिखंडी च महारथा. महारथः देन कंटिन्यू. श्रीखंडी च महारथः दृष्टद्युम्नो नॉट द्युम्नो, द्युम्नो दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान्तत् मुः पृथक् पृथक् सग्मोऽसौ युधिष्ठिरः. युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः शङ्खं दद्मौ. शङ्खं दध्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च पणवानकगोमुखा पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत् शंखान दध्मुः. शङ्कान् दध्मुः शंख से ख. शङ्कान् दध्मुः प्रताप शङ्कान् दध्मुः पृथक् पृथक् करेक्ट. से से शंखा कॉन्फिडेंटली. शंखान दत मुफ शंखान दत मुफ पृथक पृथक सघोषोधार्तराष्ट्राणाम हृदयाने व्यधारय हृदयाने व्यधारय हृदयानि व्यधारय व्यधा हृदयानि व्यधारय व्यधा. नभश्च पृथिवी चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिद्व धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसंपाते धनुरुद्यम्य पाण्डवः See, ऋषिके in the competition, they will not allow you to change like this, or they will nod, or they will say no, and then you will change. You should be able to do that on your own confidently, darling. You cannot be looking for my approval, right? So what Yes. you will say? Say from here, Athavyavasthitan, from there you start. अतः व्यवस्थित अथ थ महाप्राण. सेम आइडिया. अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिद्वजः
ध्वजः प्रवृत्ते शस्त्रसंपाते धनुरुद्यम्य पाण्डवः You are looking for my पिश nods at yes and no. Dhanurudyam. धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाहमहीपते अर्जुनौ वाच सेनयोरुभयोर्मध्ये द्रौपदेयाश्च द टु द्रौपदीयाश्च सर्व एव महारथाः किं अस्माकं तु विशिष्टाये तान्निबोधद्विजोत्तम नायका मम सैन्यस्य सन् फोरहेड नायका मम सैन्यस्य सैन्यार्थं तान् ब्रवीमि ते द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् तत् मुः पृथक् पृथक् सघोषो धार्तराष्ट्रान् ऋषिकेशः ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित् रथोत्तमम् ऋषिकेशः तो ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः Once. Give me both the Rishikeshas. First Rishikesha, which एवम् उक्तो ऋषिकेशः one? Gudakesha, Bharat. Then यस् another one. एवम् उक्तो ऋषिकेशः Chant, darling. हाँ Chant. यस् Okay, you chant Eva Mukta, then we will see the other one. Chant Eva Mukta. एवं उक्तो ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् Now give me another one. Another Rishikesh. Not the same one. Another one. संजयो वाच एवं उक्तो You ऋषिकेश नो said दैट that, my मच darling. नो Give me वेट another one. अनदर We did that in this session. We did that little while ago. I remember, I know Panchajanyam. that, पाञ्चजन्यो ऋषिकेशः देवदत्तं What धनञ्जयः we will do now? I'll just ask you simple ones. Okay, let us see. So then you will get confidence. Purujit. पुरुजित् कुन्तिभोजश्च शैभ्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च नायका सर्व नायका मम सैन्यस्य सैन्यार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च ततश समितिञ्च कृपश्च समितिञ्च ततः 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 शङ्खाश्च भे ततः ओ शङ्खाश्च ततश्वे ततश्वेतैर्हयैर्युक्ते दोसा ततः शङ्खाश्च यु स्टार्ट नाउ
भैर्यश्च पणवानक गोमुखाः पणवानक पणवानकगोमुखाः ततश्वेतैर् ततश्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः हास्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च नो डार्लिंग नो दृष्टद्युम्नो दृष्टद्युम्नो धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः प्रवृत्ते प्रवृत्ते शस्त्रसंपाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाहमहीपते योत्स्यमानान् योत्स्यमानानवेक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः अयोर्मया कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे समुद्र यू विल लूज ऑल योर मार्क्स ओवर हियर. ओके नाउ वी हैव करेक्टेड इट सो मेनी टाइम्स सो इफ यू डोंट वांट टू करेक्ट योर सेल्फ देन डोंट क्राई व्हेन यू विल नॉट गेट अ प्राइज यू विल लूज योर मार्क इट कांट बी करेक्टेड सो मेनी टाइम्स यू विल हैव टू कीप इट इन माइंड. कैर्मया कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं य एते अवेक्षेहम् दैट्स नो अवेक्षेहम् दिस आल्सो करेक्टेड योत्स्यमानानवेक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य भीष्मद्रोणप्रमुखतः भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति अभी हरिः ॐ वेंट श्रीगुरुभ्यो नमः हरिः ॐ ओके फाइन ओके स्टिल वी नीड टू पॉलिश इट्स नॉट हैपन रियली नाइसली मेमोरी आई कुडंट टेस्ट वी आर करेक्टिंग स्टिल प्रोनाउंसिएशंस ओनली यू नेवर हैड अल्प प्राण महाप्राण इश्यूज व्हाई आर यू डेवलप्ड अ न्यू प्रॉब्लम. You are very clear cut about what is Alpaprana and what is Mahaprana. Yes. Are you learning from somebody else also? No. Then why this happened? Vani is also teaching me. You are also teaching me. Then who else is teaching you? Nobody else. Why then this Mahaprana issue is coming? Can you ask Dhvani to work with you Alpa Prana Mahaprana? That's Samudyame, Dhanurudyamya, Bharatarashtrasya. Can we work on this, darling? Yes, ma'am, You need to. yes. So tomorrow I'll see you again. You correct all these. Watch your own video. That will give you clarity. Okay. So let's Okay. keep our spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Oh.
Mario, Shanti. lots of blessings to you, loads of love to you, darling. Practice well, watch your own video, and come tomorrow confidently. Don't look at me for whether I'm doing yes or no. You chant with your own confidence. Don't lose your confidence, sweetheart. Question. Yes, you take Bunny's help. Will you? Yeah. All right. Shall we keep now? Yes, I should Okay. Hari Om. be. Good night, dear. Sleep well. Love you.